कृष्णा तुमको भी थोड़ा सा माखन देगा, लोगे? ये नटखट माखन चला रहा था, मैंने इसे मना किया और इससे माखन वापस ले ला। मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाभवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाभवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां सत्त्वं बहुमतः भूत्वा यास्यसि लाघवन्